महाभूतानि पंचीकृत पंचमहाभूतानां बीजाक्षराणि विनियुज्य कस्य महाभूतस्य कस्मिन्नर्थे विनियोगः भवति इति अस्मिन् श्लोके 50तमे श्लोके जी 51तमे श्लोके 50तमे श्लोके विवरणकारः विवरणकारेण तत्प्रतिपादितम्। जी प्रासंगिकम् इति पूर्वत्र संबध्यते सर्गक्रमे अनुपयोगात् प्रासंगिकत्वं वर्णाद्याभिधानेऽपि समानम् एतद् व्योम्नि मरुदित्या अयम् अर्थः व्योम्यन्तर्भागे क्वचिदेव वायु तस्मिन्नन्तर्भागे क्वचिदेवाग्नि एवम् आपः पृथिवी च पृथिव्यामप्यन्तर्भागे सर्वभूतानि एवमित्युत्पन्नानाम् इति परतत्त्वे क्वचिदेव प्रकृतिरिति तावद् उक्तं क्वचिद् अभ्येति बिन्दुतामिति प्रकृतावप्यन्तर्भागे क्वचिदेव महान् एवम् अहङ्कार आकाशश्चेति द्रष्टव्यम्। अच्छा तदुक्तम् वश्यस्तम्भनचर्यातं शान्तिपौष्टिके पठिकम् आदिशब्दे प्रासंगिकम् इति पूर्वत्र सम्पद्यते। अत्र प्रसंगः किं चलति? प्रसंगः पंचमहाभूतानां मंडलानि तेषां बीजाक्षराणि और येषाम् पंचीकृत पंचमहाभूतानां वश्यं स्तम्भनम् उच्चाटनम् इत्यादिषु कस्मिन् विनियोगः भवति कस्मिन् प्रयोगः भवति इत्यत्र प्रसंगः। प्रासंगिकम् इति पूर्वत्र सम्बध्यते सर्गक्रमे अनुप्रयोगात्। सर्गक्रमः किम्? सर्गक्रमे अनुप्रयोगात्। सर्गक्रमे अनुप्रयोगात् प्रासंगिकत्वम्। तस्य प्रसंगः कथम्? यतोहि सर्गक्रमे सृष्टिक्रमे यस्य विनियोगः भवति अस्य विचारः क्रियते न अनुपयोगात् प्रासंगिकत्वम्। वर्णाद्यभिधानेऽपि समानमेतत् व्योम्नि मरुत् इत्यस्य अयम् अर्थः। व्योम्नः अंतरभागे क्वचिदेव वायुः तस्मिन् अंतरभागे क्वचिदेव अग्नि क्वचिदेव आपः पृथिवी च। तो एकैकस्मिन् आकाशे यथा पुरा पंचीकरणरीत्या भवति पंचीकरणं तस्य स्वभागं द्विधा विभज्य यथा व्योमे आकाशे अवशिष्टम् अर्धं भागं शुद्धं भवति व्योमः अर्धे भागे चतुर्धा विभज्य तत्र भवति वायुः अग्नि अपां पृथिव्याश्च अंतर्भावः। तो पृथिव्याम् अंतर्भागे सर्वभूतानि एवं इत्थमुत्पन्नानां स्थितिः इत्यर्थः। परतत्त्वे क्वचिदेव प्रकृतिरिति तावदुक्तं क्वचिदभ्येति बिन्दुतां क्वचिदभ्येति बिन्दुतां सर्वत्र नहीं क्वचित् बिन्दुताम् अभ्येति। प्रकृतौ अपि अन्तर्भागे क्वचिदेव महानेव क्वचिदेव महानेव क्वचित् महान् नाम महत्तत्वम् और क्वचिदेव अहङ्कारः त्रिविधो अहङ्कारः आकाशश्च इति द्रष्टव्यः। अत्र सृष्टिक्रमः एवमेव भवति। ब्रह्मणो अव्यक्तम् अव्यक्तात् महत् महतो अहङ्कारः अहङ्कारात् पंचतन्मात्राणि पंचतन्मात्रेभ्यो पंचमहाभूतानि पंचमहाभूतेभ्यो हिलं जगत्। अस्य संग्रह श्लोकः वर्तते ब्रह्माण्डं पार्थिवम् एतत् सर्वभूतास्मदोदरम् जलाद्यावरणैरैकैव सप्तभिर्बहिरावृतम्। ब्रह्माण्डं पार्थिवं भवति। ब्रह्माण्डं नाम ये संपूर्णं सृष्टिजातं पार्थिवं भवति और संपूर्णं भूत सर्वभूतास् अस्य भूतास्पदोदरं सर्वं यत्किमपि वर्तते भूतभौतिकं तत्सर्वम् अस्मिन्नेव ब्रह्माण्डे अन्तर्भूतम्। ब्रह्माण्डं जलात् ब्रह्माण्डात् पार्थिवात् बहिः जलस्य आवरणं वर्तते। जलस्य बहिः अग्नेर्बहिः मरुतः मरुताम् आवरणस्य उपरि वर्तते ज्युम्ना आवरणम् आकाशस्य आवरणम्। तो अस्य उपादेयता किम्?
लयादि उपयोगितया एक संसृष्टौ अनुपयोगित्वात् सृष्टि उपयोगः तत्र भवति सृष्टिक्रमः बहुधा व्याख्यातम् किन्तु लय एक वैयासिक्य लय प्रक्रिया वर्तते तत्र पृथिव्यादीनां पञ्चमहाभूतानाम् अन्योन्यस्मिन् स्वेषु स्वेषु गुणेषु लयः क्रियते गुणानां च अन्योन्यस्मिन् लयः क्रियते महाभारते अनुस्मृत्यां यद्वा यस्मिन् अत्र प्रक्रिया वर्तते अस्य नाम वैयासिक्य लय प्रक्रिया शंकर भगवत्पादानां यत् पंजीकरणात् अपि प्राचीना प्रक्रिया वर्तते लय प्रक्रिया पृथ्वी या तो मे घ्राणम या तो मे रसनम जनम रूपम हुताशने या तो स्पर्शम में या तो मारुते शब्दमाकाशम अभ्येतु मनोवैकारिकम पुनः एवं होति लयक्रम तो अस्य लयक्रमे उपयोगिता वर्तते भूतसंहार सर्गादि ग्रहणम् भूतसंहार से व्याप्यस्येव हि व्यापके संहारः सुप्रतिपादो भवति तो अत्र व्याप्यत्व सूक्ष्मत्व तारतम्येन वह्निः एवं मोहनीयं यत् जलं पृथिवीम् अपेक्षा व्यापकतरं सूक्ष्मतरं च तद्वद् वह्निः जलम् अपेक्षा सूक्ष्मं व्यापकं च तो यथा स्थूलस्य संकुचितस्य अव्यापकस्य सूक्ष्मे व्यापके लयः भवति एवं अन्योन्यस्मिन् लये अत्र लयः नाम अस्य चिन्तनमपि भवति इदानीं वैयासिक्यलय प्रक्रिया भवति तदानीम् अस्य चिन्तनं क्रियते ततः पंचमहाभूतानाम् अव्यक्ते त्रिविध अहंकारे अहंकारस्य महत्तत्वे महत्तत्वस्य अव्यक्ते अव्यक्तात् परते परब्रह्मणि स्वात्मनि स्वात्मना ऐक्यं व्यभाप्यते एकी भावस्त्वया मेस्तु न मे जन्म भवेत् पुनः अनिर्णो गन्तुमिच्छामि तद्विष्णोः परमं पदं परम पदम इति महाभारते उक्तिः वर्तते तो व्यापके संहारः सुप्रतिपादः भवति व्याप्यस्य व्यापके संहारः सुप्रतिपाद्यः भवति सुप्रतिपादो भवति स्पष्टं जातम् यदुक्तं पूर्वपूर्वं वाच्यवाचकरूपम् इत्यादि अस्य अयमेव अर्थः अस्य तत्र सप्रयोजनत्वमपि तु भवितव्यं यथा भवता प्रोक्तम् अस्य का उपादेयता कुत्र उपयोगिता तो तत्र मरुतादीनां वायोः व्यापकत्वम् आकाशम् अपेक्षा आकाशस्य वायोः वायुम् अपेक्षा व्यापकत्वम् इति अस्य सिद्धान्तस्य लय प्रक्रियायाम् उपादेयता उपयोगिता भवति इति ये किं नामधेय एतेषाम् अटलानंद स्वामिनाम् अस्यापि विवादः वर्तते विवरणस्य प्रक्रियाकार विवरण ये प्रक्रियाकारः कः खलु तत्र सर्वैः अटलानंद इति प्रायशः सर्वेभ्यः स्वीक्रियते अग्रे पठ्यताम् जी स्वामी जी यदुक्तं तद् तथा ध्वनि आयाति पूर्वं पूर्वं वाच्यवाचकरूपम् इत्यादि पूर्वपूर्वमेव वाच्यवाचकयोः अन्योन् पूर्वपूर्वे संहारः भवति पूर्वं पूर्वं वाच्यवाचकरूपं भूतगतयोः इति यथा स्पर्शस्य शब्दान्वितस्य एकं कार्यं कुत्र वर्तते स्वामी चरण ये 35वें श्लोके वैकारि यथा स्पर्शस्य शब्दान्वितस्य एकं कार्यं वायुर्यथा चाकाशस्य वायुआदि चतुरन्वितस्य एकं कार्यं स्थूलाकाशः तथा च तैजस अहंकारस्य शब्दान्वितस्य एकं कार्यं श्रोत्रमित्यादि अवबोद्धव्यम् इत्यभिप्रायः तत्र कार्यं कार्यकारणभावः यद्यपि अत्र नास्ति तथापि तत्तत् स्पर्श इत्यादीनां त्वगादिसम्बन्धात् श्रोत्रम् इत्यादि अवबोद्धव्यम् इत्यभिप्रायः तैजसा श्रोत्रादीनां वैकारिकात् वागादीनाम् इत्यर्थः तो येषां संयोगः कथं भविष्यति वाक् श्रोत्रेन्द्रियः त्वक्
हस्तस्पर्शः हस्तेन भवति, आदानं हस्तकार्यं, हस्तेन वस्त्वक् भवति, स्पर्शः स्पर्शः हस्त इन्द्रियः, और भवति गमनं चक्षुरिन्द्रियः, घ्राणं वायु इन्द्रियः, रसना मूत्रेन्द्रियः। तो एवं एतेषां ज्ञानेन्द्रियाणां कर्मेन्द्रियाणां तत्तन्मात्राणां और तेषां भूतेभ्यः पंचमहाभूतेभ्यः समन्वयः भवति। और अत्र विषये क्वचित् पाठविपर्ययः भवति। वैकारिकात् जातानि श्रोत्रं त्वच्चक्षुषी तथा जिह्वा घ्राणं च पञ्चैव तानि बुद्धीन्द्रियाणि हि। वैकारिकात् अहङ्कारः, त्रिविध अहङ्कारः भवति। वैकारिकः सात्विकं तामसं राजसं। वैकारिकात् ज्ञानेन्द्रियाणि जायन्ते, तामसात् पंचमहाभूतानि, और राजसा कर्मेन्द्रियाणि। बुद्धेः तत्तदर्थनिश्चयार्थानि इन्द्रियाणि बुद्धीन्द्रियाणि प्राणस्य तत्तदर्थकरणार्थानि कर्मेन्द्रियाणि इति भेदः। तन्मात्राणां ये अत्र पाठविपर्ययः वर्तते, पाठभेदः वर्तते। क्वचित् तु अहङ्कारात् तैजसात् एव अहङ्कारात् श्रोत्रादीनाम् उत्पत्तिर्भवति, वैकारिकात् वागादीनां ज्ञानेन्द्रियाणाम्, और तामसात् पंचमहाभूतात्। तन्मात्राणां स्पर्शशब्दाद्याख्यात एव श्रोत्रादि अर्थत्वं सिद्ध्यति, सिद्धम् इति वागादि अर्थान् वागाद्यर्थान् आचार्यो वचनादाने इति। आचार्यः शङ्कराचार्यो इति। मूलम् आचार्याणां भवति, विवरणं पद्मपादाचार्याणां भवति, और ये योगक्रमदीपिका भवति अटलानन्दनाथस्य, अटलानंद स्वामिनः। समनो बुद्धिरहंकार चित्तम अपि करणम करणम इति। श्रोत्रादीनां बहिकरणत्वाद् एतदस्मात् एतदन्तःकरणसमर्थात् भवति। महत्तत्वस्य अंश एव मनश्चित्तम् अपि। यद्वा तेजसा अहंकार कार्यम उभयम् इति केचित् उभयेन्द्रियाण्यपि वैकारिक अहंकार कार्याण्याहुरिति तत्र क्रमभेदः वर्तते। मूले पठ्यतां भवि जी स्वामी जी। प्रणमते ओम नमो नारायण स्वामी। नाटनावारे मूले भूतेन्द्रियार्थै इत्याकाशादीनि भूतानि श्रोत्रादीनि वागादीनि चेन्द्रियाणि शब्दादयो वचनादयश्च इत्यर्थः। मूले मूल प्रपंच सार मूले भूतेन्द्रिय इंद्रियार्थैरित्याकाशादीनि भूतानि श्रोत्रादीनि वागादीनि छेन्द्रियाणि शब्दादयो वचनादयश्च तदर्थः। वचनादीनामपि ग्रहणाद् अपेक्षिको संघातः न तु नित्यः। ततश्चाग्निमन्त्रादिषु वर्णतत्त्वार्थमेतत् महागणपत्यादिषु महद् अहङ्कार मनोयोगो अनुष्टुवादिषु त्वगादि धातुयोग इत्येवं सर्वम् अवबोधव्यम्। अत्र तत्त्वपञ्चविंशतिके स्वार्थे कः तत्रोक्तं प्रमादपाठः। तत्र प्रमादः चतुर्विंशति तत्त्वानि सन्ति प्रसिद्धानि। तो तत्र चतुर्विंशति तत्त्वानि प्रसिद्धानि। तो पंचविंशति इत्यस्मिन् भवतां कः स्वार्थः? कोष्टके लिखितम्। यदि पुनः मूलम् अवलोक्यते भवता, तत्र कोष्टके लिखितम्। ये किं भवति, एकः दोषः वर्तते तत्र, कश्चित् दोषः तत्र लिखितम्, इदानीं न स्मरति। मूले कोष्टके लिखितम्। तत्र मूले कोष्टके लिखितम् अतिप्रसङ्गः
अतिप्रसङ्गदोषव्यावर्तनाय अतिप्रसङ्गदोषः कोष्टके लिखितः तत्त्वपञ्चविंशतिके स्वार्थे कः अयम् अभिप्रायान्तरं माह तत्त्वपञ्चविंशतिका विंशतिका इत्यत्र तत्त्वकल्पनाया इत्यस्य इति विशेषः कुत्सितत्वं नित्यताभ्युपगम एवम् इति भावः अग्रे पठ्यताम् ध्यानन्ततैश्चेति गायत्र्यादिषु वर्णतत्त्वापेक्षयायं सङ्घातः तथा शब्देनापि पूर्व अवदित्य अवगमादेति भावः मूले करणे अपेक्तैरिति नित्यः सङ्घातः मनो अहङ्कार बुद्धिचित्तानि तु करणानि चतुर्विंशतितत्त्वाभिप्रायम् एवैतत् अत्रापि सूक्ष्म अभिप्रायान्तराम् आह तत्त्वान् युक्ता नित्यादीना इह चित्तशब्देन प्रकृति विवक्षित तब्येति वीक्षितव्या इति भावः अत्र यदा अन्यत्र शैवागमे प्रकृतिः पृथक् न गण्यते चित्तम् एव प्रकृति आगमिकानां गृहे आगमिकानां मते भवति किं भवति अन्तःकरणत्रयम् अन्तःकरणत्रिदयं भवति तत्र अहङ्करणं यथा वेदान्तमते अन्तःकरणचतुष्टयं स्वीक्रियते तद्वत् अत्र अन्तःकरणत्रयम् एव भवति अंतःकरण चित्तशब्देन प्रकृतिः विवक्षितव्य इति भावः केवलं एकः राजानक आनन्द इति आनन्दराजानक इत्यनेन षट्त्रिंशत्तत्त्वसन्धोः इति ग्रन्थे लिखितं तत्र चित्तम् एव प्रकृतिरेव चित्तं तदेव मतम् अत्र समर्थितम् इह चित्तशब्देन प्रकृतिर्विवक्षितव्या इति भावः सिद्धमर्थं दर्शयति तत इति गायत्र्यादिषु एवमपि वर्णतत्त्वन्यासः स्यात् इति आशयेन विकल्पः इ वर्णतत्त्वन्यासः गायत्र्याध्यानं स्मर्यते भविभट्जी जी स्वामी चरण मुक्ता विद्रोमहेम नीलधवलच्छाये मुखैश्रीक्षणैः न स्मर्यते युक्तामिन्दनिबद्धरत्नमुकुटां तत्पार्थवर्णात्मिकां तत्पार्थवर्णात्मिकां गायत्रीं वरदां भयाङ्कुशकुशा शां शुभ्रकपालाङ्गुणां शङ्खं चक्रमधारविन्दयुगलं हस्तैर्वहन्तीं भजे तो अत्र तत्पार्थवर्णात्मिका इत्यस्य को अर्थः एकैकवर्णस्य एकैकं तत्त्वं भवति जी तकारेण पृथिवी सकारेण अप वीकारेण अग्निः तूकारेण वायुः रवाकारेण आकाशः ण्यंकारेण गन्ध एवं उपरि कृत्वा धियो यो नः यकारेण धिकारेण मनः यहकारेण बुद्धिः यहकारेण अहङ्कारः नहकारेण न प्रचोदयात् इत्यत्र भवति पंचम अंतःकरणम् गायत्र्यादिषु एवमपि वर्णतत्त्वन्यासः स्यात् इति आशयेन विकल्पः तो गायत्र्यासु चतुर्विंशति अक्षरा गायत्री भवति न जी स्वामी तो तत्र गायत्र्याः चतुर्विंशति अक्षरेषु चतुर्विंशतितत्त्वानाम् एव आग्रहः वर्तते तो कोष्ठके अनेन अस्य टीकाकारेण पद्मपादाचार्यवर्येण पञ्चविंशतितत्त्वानि एव स्वीकृतानि चतुर्विंशतितत्त्वपक्षः तत्र कुत्सितं तत्र किम् अतिप्रसङ्गः इति लिखितं व्यवहारशेषतया केवलतत्त्वन्यासे तु ईश्वरादीनि एव तत्त्वानि स्युः यदि केवलं तत्त्वन्यासः क्रियते तत्र भवति ईश्वरादीनि ईश्वरः अपि भवति तेन पञ्चविंशतितत्त्वानि सन्ति और यदि गायत्र्या तत्त्वन्यासः क्रियते वर्णतत्त्वन्यासः क्रियते तर्हि तु चतुर्विंशत्यक्षराणि एव भवन्ति केषाञ्चित् मन्त्राणामिति योग इह तत्त्वयोगः अर्थात् सोऽपि तत्तत् मन्त्रोचितो योगावसरे कार्यम् इति गम्यते
तो तत्त्वयोगः तत्त्वानां ये तत्त्वयोगः भवति अस्य वेदान्तप्रक्रियायां परिसङ्ख्यानम् इति नाम भवति। ये उपात्त पुण्यपाप किं भवति श्रवणपरः विद्वान् परिसञ्चक्षित यावत् प्रतिबन्धक्षयेन यत् चित्तैकाग्र्यता सम्पादितुं न शक्यते तावत् परिसङ्ख्यानं कुर्यात्। विद्वान् परिसञ्चक्षित तो परिसङ्ख्यानमेव परिसङ्ख्यानं कुर्यात्। परिसञ्चक्षित उपदेशसाहस्र्यामेवं वर्तते। तो तत्तन्मन्त्रोऽयो योगावसरः योग इह तत्त्वयोगः तत्त्वानां तत्र व्यावर्तनपूर्वकं व्यावर्तन यद्वा तत्र किं भवति अध्यारोपापवादन्यायेन आत्मनि तत्त्वानि आरोप्य पश्चादैकैकं कृत्वा येषाम् अपवादः कृते सति योऽवशिष्यति तस्मिन्नेव आत्मबुद्धिः क्रियते। अस्य नाम तत्त्वयोगः। तत्र च एवं प्रयोग अग्रे वक्ष्यति तत्त्वप्रयोगः तत्त्वयोगः। अच्छा ये एकः परिसङ्ख्यानम् अपरः तत्र तत्त्वयोगः। वर्णतत्त्वानि मूलाधारादि आषोडशान्तं व्यवस्थितानि संकल्प्य। वर्णतत्त्वानि कानि? वर्णतत्त्वानि मूलाधारे तत्र हकार लकार क्षकार इति आज्ञाचक्रम् आरभ्य पुनः मूलाधारम् आगत्य तत्र बकार शकार शकार सकार इत्यत्र पृथिव्यादीनां भावनाक्रियते पृथिव्यादीनां चिन्तनं भवति। तदनन्तरं बादिलान्तं बकारम् आरभ्य लकारपर्यन्तं भवति स्वादिष्ठाने डकारम् आरभ्य फकारपर्यन्तं मणिपूर्वे ककारादि ठकारान्तपर्यन्तम् अनाहते और आदि अकारादि हकारान्तपर्यन्तं भवति तत्त्वानि। तो वर्णानि तत्त्वानि अत्र विपरीतं भवति। ठकारम् आरभ्य अकार यद्वा अहकारपर्यन्तं मूलाधारात् आषोडशान्तं व्यवस्थितानि षोडशान्तपर्यन्तं व्यवस्थानि संकल्प्य क्रमेण वर्णैः संहृत्य अमृतं आश्रावयेत् इति। आदौ मूलाधारम् आरभ्य और षोडशान्तपर्यन्तम् अकार क्षकार तदनन्तरं ब्रह्मरन्ध्रे 20 वारं मातृका उच्चारणेन अकारादि क्षकारान्तानां सहस्रादिचिन्तनं क्रियते। तस्य उपरि भवति मूलाधारम् आरभ्य 12शान्तं तस्य उपरि षोडशान्तं। तत्र बिन्दुः नाद एक भागवते वर्तते। भागवते मनोवैकारिकं पुनः वाचिवैकारिकं पुनः वाचं वर्णसमाम्नाये तमोंकारे स्वरेण्यसेत् ओंकारं बिन्दौ नादेतु तं च प्राणे महत्यम् तं च प्राणे महत्यम् अकारश्च उकारश्च मकारश्च बिन्दुकः अग्रे वक्ष्यति। विश्वस्य तेजस प्राज्ञः तुर्य आत्मा समन्वयात् आत्मयाजी उपशांतात्मा आत्मस्थो न निवर्त। एवं भवति संहारक्रमः। संहारन्यासेन प्राणायाम सहितेन वा संहारः। स्पष्टं जातम्? मात्रिकानां तत्त्वयोगः इत्यनेन किम् अभिप्रेतम्? वर्णस्य योगः ऐसा तत्त्वयोगः। ये मूलाधारे षट्चक्रेषु वर्णान् एकैकस्मिन् दले वर्णाः भवन्ति वर्णाक्षराणि तान् अन्योन्यस्मिन् प्रविलाप्य 12शान्तपर्यन्तम् तेषां प्रविलापनं कृते सति ततः अमृतस्रावेण पुनः एतेषाम् आप्लावनं क्रियते। अस्य नाम भवति वर्ण तत्त्वयोगः। अनेन अस्मिन् तत्त्वयोगे 24 एव वर्णानि भवन्ति 24 एव तत्त्वानि भवन्ति। वर्ण येषां नाम वर्णतत्त्वम्। आदिशब्देन देहशुद्ध्यादिग्रहणम्। तो तत्त्वयोगा ईदृशः और देहशुद्ध्यादिग्रहणं तत्र केषाञ्चित् मते देहन्यासं कृते सति ब्रह्माण्डे वा सर्वेषां वर्णानाम् अन्योन्यस्मिन् प्रविलापनं कृते सति और 12शान्ते
प्राणम जीवे जीवम परमात्मना संयोज्य शरीरम संशोष्य आदौ अस्य शोषणं भवति यं यं बीजम् उच्चार्य तदनन्तरं सूक्ष्म संकोच शरीरस्य दाहः भवति तदनन्तरं वं वम् इत्यनेन मृतस्य स्रावः भवति तदनन्तरं भवति लं लम् इति बीजेन परमदिव्यशाम्भव शरीरम् उत्पाद्यते शरीरम् उत्पाद्य जीवात्मानं द्वादशान्तात् हृदयकमलम् आनीय स्थाप्यते अस्य नाम भवति भूतशुद्धिः। तो एकस्तु तत्त्वयोगादीनि तत्त्वयोगः उपरि प्रोक्तम् आदीति पदेन देहशुद्ध्यादि ग्रहणम् कर्मोपैतैः अव्यक्तमहदहं कृति भूतानि इत्यनयोरन्तरेण देहं संहृत्य सृजेत आदौ संहारः भवति तदनन्तरं परमदिव्यशाम्भव शरीरम् उत्पादय स्वाहा अवतर शिव येषां मन्त्राः सन्ति आगमेषु तन्त्रागमेषु येषां मन्त्राः सन्ति और एभ्यः मन्त्रेभ्यः नूतनं दिव्यं परमदिव्यशाम्भव शरीरम् उत्पाद्यते तेन शरीरेण ये देव्यर्चनं यत्किमपि श्रीचक्रार्चनादिकं यत् क्रियते तद्दिव्येन परमदिव्येन शरीरेण नो चेत् महत् अपचारः एव तावत् स्यात्। तो अस्य नाम सर्गन्यासः और संहारन्यासः आदौ संगृह्य तदनन्तरं सृष्टिक्रमेण ब्रह्मणः सकाशात् अविद्याशवलं ब्रह्माण्डम् उत्पाद्य तदनन्तरं महत् अव्यक्त अहंकार इति क्रमेण तदनन्तरं पंचतन्मात्रा तदनन्तरं पंचज्ञाने तदनन्तरं पुर्यष्टकं तदनन्तरं इंद्रियाणां विषयः शब्दस्पर्शादीनि और ज्ञानकर्मेन्द्रियाणि तदनन्तरं ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि तदनन्तरं ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि और येषां मनोबुद्धिचित्त अहंकारादीनि एवं सृष्टिक्रमम् आसाद्य किं भवति सृष्टिक्रमः आदौ संहारः तदनन्तरं सृष्टिः। तर्हि उपरोक्तं देहं संहृत्य सृजेदिति अस्य न्यासावसरे शारदापटलेपि अस्य बहु वर्णनं वर्तते। संहारक्रमेण संहारन्यासेन प्राणायामसहितेन वा संहारः प्राणायाम संहारः कथं तत्र अकारे हंस इति प्रयोगेन हंस इति योजनेन प्राणायामः अपि भवति अतः यदा उपरि यदानीं मूलाधारम् आरभ्य षोडशान्तपर्यन्तं प्रतिदले प्रतिवर्णानां संहारः क्रियते तदानीं वङ् हंसः शं हंसः तदानीं हंसः भवति और यत्न हंसः भवति यदानीम् उपरिष्टात् अधः अवरोहः क्रियते तदानीं सोऽहं भवति। प्राणायामपूर्वकं तत्र सोऽहम् इति वचो हि न उच्चार्यते सा इति उक्ते सति हकारेण बहिर्याति सकारेण आविशेत् पुनः एवं प्राणयोः सञ्चारपूर्वकं वर्णानां यत् चिन्तनं भवति तद्भवति प्राणायामसहितेन वा संहारः। तथा सर्गन्यासेन सर्ग इति तत्र प्रणवेन परतत्वेन वा तत्त्वावस्थां विभाव्य प्रणवेन विचिकीर्षु घनीभूतेषु घनीभूत इति वयं संभाव्य प्रकृतितत्वेन प्रकृतितत्त्वम् उत्पाद्य पुनः प्रणवषट्केन इच्छादि सत्त्वादि त्रिदयादिकं पुनः प्रणवत्रयेण प्रणवषट्केन ओम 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 इति षड्वारम् उच्चार्य प्रणवत्रयेण माया तत्शक्ति तदगत अपूर्वाभिव्यक्तिं च विधाय महदादितत्व अग्रे किं लिखितं मंत्रैः महदादितत्वमन्त्रैः तत्तत्सर्गं विभाव्य पंचीकरणं भावयेत शैव वैष्णवादिपाठेषु इत्यपि अपि समानमेतत् इति। अग्रे पठ्यतां मूले सत्त्वं रज इति स बिन्दुर्भवति त्रिधा त्रिधेति प्रागुद्दिष्टद्विभेदाविधानं तस्या इति परप्रकृतिग्रहणमित्याह मूलकारणभूताया
इति नैवं विकृताया महदादिरेव वेत्ति भावः मूले तत्सम्बन्धात् इति गुणविकाराणां प्रागुक्त महदादि अखिल विकारेष्वे अवान्तरविभागतयानुगतिकथनं तत्सम्बन्धस्तदन्वयः भेदतृतीयै इति शान्तघोरमूढादिलक्षणैरनेकविधैरित्यर्थः अभिप्रायान् शांत घोर मूढ़ इत्यादि लक्षणानि भवन्ति सत्वरज तमसाम्। मूढ़ः भवति तमसः, घोरः भवति रजः, शान्तः भवति सत्त्वम्। इत्यादि लक्षणैः अनेकविधैः अभिप्रायान्तरं माह तयाः त्रिगुणात्मकः त्रिगुणात्मकत्वं तस्याः प्रकृतेः त्रिगुणात्मकत्वम्। न्यास योग विशेषांश्चेति न्यास योगान् वक्षमाण न्यासान् इति न्यास योग एक वारं पूरी उपरि आगतः। तत्र न्यास योगादय इति पदम् आसीत्, किन्तु न्यास योगः अत्र एकवारं पठ्यतां, निरदेन पठ्यतां। न्यास योगः किम् इति पठ्यताम्। न्यास योग विशेषांश्चेति न्यास योगान् वक्षमाण न्यासान् इति प्रणवादिष्विधि प्रणवहिर्लेखयो श्रीबीजादीनां च ग्रहणं न्यासस्य पृथक्कृत्वे त्रैपुर गायत्र्यादीनामपि त्र्यंशशालीनां ग्रहणं कामानुरूपेणेति अन्यतम कतिपय समस्तानुष्ठानम् उक्तं यद्वा वेदादि तत्तदर्थ वशीकरणं कामना तदनुसारेण इति दर्शयत्रीति प्रपञ्चयतीत्य अधः सम्बन्धः देवा ब्रह्म विष्णु रुद्रः सूर्य अवयवग्नयो वा स्वर उदात्तस्वरिताः मरुतः प्राणादयः आवहादयो वा वैश्वानरा अग्नयो गार्हपत्यादयः कालभूतादयः शक्त्या इच्छाद्य उत्साह परोमन्त्रशक्तयो वा प्रसिद्धा वेत्ति विवरणं पिङ्गले ईडा सुषुम्ना व इत्यर्थः अन्यच्चेति त्रिदोष त्रिलिङ्गादिग्रहणं तत्सम्बन्धे त्रिदोषः कफवातपित्तः, त्रिदोषः कफवातपित्तः। त्रिलिंगादिग्रहणम, त्रिलिंगम मूले चल बाण इतर स्वयंभू बाण और इतर लिंग। त्रिदोषा कफवात पित्ता त्रिलिंगा स्वयंभू चल स्वयंभू बाण इतर लिंगत्रयादि ग्रहण तत्संबद्ध इति अग्रे पठ्य। कारणता अनुगम्य इत्यर्थः लोकानां स्थितय इति सूर्योदयाद्य भावे विश्वक्षया स्यादिति भावः चरन्त्यविरतम् इति प्रसिद्धमण्डलाकारेणोदयादिकम् उक्तं सूर्येन्दु वैश्वानरा रजः सत्त्वतमो अभिमानिन इति मण्डलत्रयोपेतम् इति अयम् इह प्रयोगः हम सूर्यमण्डलाय नमः इति नाभिपद्मे विन्यस्य ब्रह्मवेदानुदात्त प्राणभूर्लोकगार्हपत्य भूतेच्छा धर्मपिङ्गला वातानप्यन्त्य तमक तमकतिपय समस्ततया तत्र विन्यस्य सम्पूज्य मूलाधारोत्थित चिदग्निशिखया सहोत्तरतो संहारक्रमेण षोडशान्तस्थानन्दान् अमृतमण्डलान्तर वेश्या अमृताम् अस्रावयेद् इति चरन्तीति चरगतिभक्षणयोरिति धातुः परमानन्दम् इति यदुक्तं मां षोडशान्तस्थित अमृतमय इति। एवं तावत् अग्निसूर्यादि देवता विषये तत्वानि युक्तानि। एतावता ये तत्वयोगादयः, तत्वयोग इत्यस्य बहुविधः प्रकाराः सन्ति, ते सर्वे अत्र निर्दिश्यन्ते। अच्छा, किञ्चित् शिवार्कमणि दीपिकाम् अवलोकयामः। एवं मणि ये सन्ति गता वा? प्रणम्यन्ते स्वामिचरणः। अस्मि स्वामिचरणः। पादस्य PDF फैल् अत्र प्रदर्श्यताम्। जी। मृत्योस्तुल्यं त्रिलोकीं ग्रसितुमतिरसात्, ये बाणभट्टस्य चण्डी शतकं वर्तते, तस्मात् उदाहरकं वा? भवता तद्दिनम् अवलोकितम्।
मृत्योस्तुल्यं त्रिलोके ग्रसितुमतिरशान् स्मृताग्निर्जिह्वा निस्वाग्निर्जिह्वा जी किं वा कृष्णाङ्घ्रिपद्मद्युतिभिररुणिता विष्णुपद्याः जी स्वामी प्राप्ता संध्या स्मरारिः स्वयमुतनुतिभिः तिस्रि इत्युह्यमानैर्देवैर्देव्यास्त्रिशूलक्षतमहिषजुषो रजतधारा जयन्। ये एक बार हम अवलोकितम ये बाणभट्टस्य स्तुति चंडी शतके न मिलित। पुनः अन्वेषयामि स्वामिचरण जी तत्र सर्वे श्लोकाः ईदृशा एव सन्ति। जी स्वामिचरण एकैकः श्लोकः एकैकं वाक्यं भवति। जी स्वामी अग्रे अस्य पीडीएफ नियोज्यताम्। स्वाभ्यात् हेयत्वावचनात् इत्यस्य उपोद्बलकत्वेन द्वितीयं सूत्रं प्रवृत्तम्। स्वाप्य अस्य पूर्वं प्रतिज्ञा निरोधात् तो अस्माकं भाष्ये वैष्णवानां भाष्ये तो सूत्रतया न स्वीकृतं। यसापि अस्य न जाने कुतस्मात् तस्य विकर्षः जातः अत्र अस्मिन् न्यस्तं वीप्यः। जी अस्माकं सूत्रक्रमे स्वामिचरण प्रतिज्ञा विरोधात् अयं सूत्रः सूत्रं न अस्माकमपि नास्ति श्रीवैष्णवानां श्रीभाष्येऽपि नास्ति। ये मन्ये यदो येषां पूर्वपक्षिणः शुद्धद्वैतवादिनः अभूवन् जी स्वामिचरण अतैव तेषां समाधानेन तत्र किं भवति बाध्यबाधाय बाध्यबोधः इत्यादिरीत्या पूर्वपक्षेण यथा प्रतिपाद्यते तम् एव सर्वादौ प्रमाणीक्रियते। जी सदैव प्रमाणं क्रियते। तदनन्तरम् अच्छा तो यथा जायया संपरिष्वक्तः न बाह्यं वेद न किंचन उपनिषत्सु वर्तते। यथा जायया संपरिष्वक्तः न बाह्यं वेद न चान्तरम् एवं प्राज्ञेन आत्मना संपरिष्वक्तो न बाह्यं किंचन वेद नान्तरम् इत्यादि श्रुतिः अंतर ऐकार्थम् अपि उपपद्यते। श्रुत्यंतर ऐकार्थम् अपि उपपद्यते। तत्र ये ब्रह्म पर्यन्तत्वं तत्र नास्ति। ऐक्यं वर्तते ऐक्यार्थमपि वर्तते किन्तु तद् ऐक्यं कस्मिन् यदा प्राणबन्धनं सौम्य मनः यद्वा सदा सौम्य स्वमपीतो भवति अत्र एकान्ततः तत् स्वमपीतो भवति जीवपर्यन्तं सर्वेभ्यः स्वीक्रियते। स्वमपीतो भवति नाम जीवपर्यन्तं जीव भावम् आसाद्य और कारणावस्थायां प्रविलीयते। अस्य ब्रह्मपर्यन्तं लयः न भवति इति पूर्वपक्षः। तत्र सन्ति जीवनात्मवादिनः प्रकृतिपरिणामवादिनः तु अत्रैव प्रधानस्य ऐक्षते ऋणाशब्दं प्रधान इति एतावत् अनेनैव निरस्ता। अत्र वादिनः आशक्यते अत्र प्रत्यवस्थिता ननु यदि भिन्नेपि ब्रह्मणि जीवस्य लयः तर्हि प्रधानेऽप्यस्तु भेदे सति एव लयः भवति। लयः प्रसिद्ध ये लय विषये एका वर्तते किम् एकस्तु वर्तते एका श्रुतिः आसीत् सदा सौम्य सम्पन्नो भवति त्वमपीतो भवति। द्वितीयः भवति द्वितीया आसीत् सूत्रेण प्राज्ञेन आत्मना संपरि यथा शकुनीसूत्रेण प्रबद्धः दिशं पतित्वान्यत्रायगनं अलप्त्वा द्वितीया श्रुतिः शकुनी इति तृतीयं भवति। तृतीया श्रुतिः यथा जायया संपरिष्वक्ता न बाह्यं वेद न चान्तरं तथैव प्रज्ञानेन तथैव वर्तते
प्रज्ञया संपरिश्वसा न बाह्यं वेद चान्तरम्। तो अत्र एकान्ततः यद्यपि ऐक्यपरा श्रुतिः तथापि ब्रह्मपर्यन्तत्वम् अत्र न सूच्यते, अनेनैव ब्रह्मपर्यन्तत्वं न सूच्यते। जी। सुषुप्त्युत्क्रान्तयोर्भेदेन च ब्रह्मपर्यन्तत्वं सदा सम्पद्य सत आगम्य इत्यत्र अत्र अपि अवस्थानयोः भेदव्यपदेशाः सङ्गच्छन्ते। तो जीवमात्रस्य ब्रह्मणि लय समर्थने एव सता किञ्चित् उपरि क्रियते। स्वामीचरणः मृत्योस्तुल्यं त्रिलोकी अयं श्लोकः वज्रपञ्जरोपनिषदि वर्तते स्वामीचरणः। वज्रपञ्जर, अच्छा वज्रपञ्जर उपनिषद। जी। अच्छा अच्छा, पठ्यतां कीदृशं वर्तते। मृत्योस्तुल्यं त्रिलोकीन्द्रसिंहरथात् स्मृता किन्नु जिह्वा किं वा कृष्णाङ्घ्रिपद्मद्युतिभिररुणिता विष्णुपद्याः पदभ्यः प्राप्ता सन्ध्या स्मरारे स्वयनुतनितिभिः इत्यूह्यमानाः देवैर्देव्यास्त्रिषु लक्षतमहिषजुषु रक्तधारा जयन्ति। अच्छा, वज्रपञ्जरोपनिषद चन्दी शतके नास्ति। नास्ति स्वामीचरणः। प्राज्ञेन आत्मना संपरिश्वक्तो न बाह्यं। उपनिषदः वर्तते स्वामीचरणः। भगवान् शैव वज्र उपनिषदः एवं लिखितं वर्तते अत्र। हाँ। जी। प्राज्ञेन आत्मना संपरिश्वक्तो न बाह्यं किंचन वेदन चान्तरम् इत्यादि श्रुत्यन्तर अन्तरैकार्थ्यम् अप्युपपद्यते। न हि तत्रापि संपरिश्वक्त शब्दस्य ब्रह्मपर्यन्तत्वं वक्तुं शक्यम्। प्रभुनो जी स्वामी। संपरिश्वक्ता तत्र प्रज्ञेन आत्मना संपरिश्वक्ता, प्राज्ञेन आत्मना जायया संपरिश्वक्ता, तेन ये तो वैष्णवानां प्रवादः भवति। वैष्णवानां राधा माधवयोः सामरस्ये किं भवति जानाति? राधां चिन्तयन् कृष्णः राधाकारः भवति। कृष्णं चिन्तयति राधा कृष्णं चिन्तयन् राधा कृष्णाकारः भवति। तर्हि येषाम् अन्योन्यात्मकत्वं भवति। एवं वयोक्तं कि उभयोः कदाचित् कदानीमपि परिचयः न भवति। जी। किन्तु तद्वद् अत्र जायया संपरिश्वक्ता न बाह्यं वेदन चान्तरं तत्र अत्र अन्योन्यभावः अत्र न भवति कस्यापि। जी। जाया परिश्वक्ता पतिर्न भवति, पति परिष्वज्य जाया न भवति। उभयोः भेदः यावत्तु भवति एव, भवति स्वामी। तन्न प्रविलीयते। जी स्वामी। प्राज्ञेनात्मना संपरिश्वक्तयोर्भेदस्य समर्थयिष्यमाणत्वात् तो ननु यदि भिन्नेऽपि ब्रह्मणि जीवस्य लयः तर्हि प्रधानेऽप्यस्तु। यदि भेदः स्वीक्रियते भवता, जीवस्य लयः ब्रह्मणि भवति तर्हि प्रधाने लयः भवति इत्यस्मिन् का आपत्तिः भवताम्? जी। तस्यापि ब्रह्मण इव जीवद्वारा तदवस्थाश्रयगत्वकल्पनेन तदुपादानत्वोपादनं सम्भवादिति चेत् न। प्रधाने लयः कथं न भवति? ब्रह्मण इव जीवद्वारा तदवस्थाश्रयत्वकल्पनेन जीवेन एव तस्य अवस्थायाः आश्रयत्वं कल्प्यते उपादान संभवात्। जी। तस्यापि अस्य ब्रह्म जीवस्य प्रधाने लयः कथं न भवति, प्रधानेपि लयः भवति इति अस्य उपोद्बलकत्वेन ये युक्तिः दीयते। जीवद्वारा तस्यापि ब्रह्मण इव तस्य प्रधानस्यापि जीवद्वारा तदवस्थाश्रयत्वकल्पनेन तदुपादानत्वोपपादनसम्भवात् इति चेत् न। चेतनस्य ब्रह्मणः श्रुतिसिद्धेन जीवं प्रति शरीरित्वेन तदयुतसिद्धाश्रयतया यथा
सुदीप्तात् पावकात् विस्फुलिंगात् सहस्रशः प्रभवन्ति स्वरूपाः तथा अक्षरात् द्विविधाः सौम्य भावाः प्रजायन्ते प्रजायन्ते तत्र चैवा तत्र वापीयन्ति इत्यादि श्रुति सिद्धं तदुपादानत्वम् उपपादयितुं शक्यम् अतु अचेतनस्य प्रधानस्य इति विशेषः विशेषात् तस्माद् उक्तस्वाप्यायात् इति हेतुरिति इति हेतुः इति उत्तरसूत्रम् अवतारयति सच्छब्देन इति मत्पदस्यास्य तत्प्रकरण पठितैः इच्छत्यादि हेतुभिः इव श्रुत्यन्तर्गतेन व्याख्यानेनापि स एव तेन प्रतिपाद्योऽयं प्रतिपाद्योऽयमीयत इति उत्तरसूत्रेण दर्शयति इत्यर्थः गतिसामान्यात् अवगतिसाम्यात् इति सूत्रार्थम् किञ्चित् अधिकृत्य अस्य न प्रधानं सशब्देन परमेश्वर एव प्रतिपाद्यते न प्रधानम् इत्याह शब्देन परमेश्वर एव प्रतिपाद्यते अत्र परमेश्वर येषां प्रक्रियायां न प्रधानं सदिदुच्यते किन्तु अत्र परमेश्वरः नाम चित्शक्तिशौरिकः शिव एव ब्रह्म ब्रह्म आदि तस्यैकस्य शिवस्य मायिकगुणप्रोद्भासि वेदां परम् जी सत्यज्ञानमयीश्वरेत्यविधयैकान्तिक्युपेता स्थितिः तस्यैकस्य शिवस्य मायिकगुणप्रोद्भासि भेदां परां विश्वोत्पत्त्यवनक्षयक्षमतमां मूर्तित्रयीं तां नमः परब्रह्मणि उमाश्लेषतः परब्रह्मणि यावत् शिवयो यावत् परब्रह्मः ब्रह्मागतिः तावत् परमेश्वर परब्रह्म एव यत्र उमा उमया सृष्टः तदानीं शिवशक्त्यात्मकः जी न प्रधानम् इत्याह अच्छा यथा अस्याम् उपनिषदि सत्पदस्य परमेश्वरवाचित्वेन गतिः तस्मिन् उपनिषदि तदेव सौम्येदमग्र्या छन्दो गया तथा सौम्य संपन्नो भवति इत्यपि इति मन्ये विलेदारण्यके वर्तते जी तत्पदस्य परमेश्वरवाचित्वेन गतिः तथा श्रुत्यन्तरेऽपि समाना वा श्रुत्यन्तरेऽपि समाना पुरुषो वै रुद्रसन्महो नमो नमः पुरुषो वै रुद्रः सन्महो नमो नमः तत्र पुरुष रुद्र इत्यनयोरपि सत्संज्ञा भवति तो सर्वोत्पत्तिः श्रूयत इत्याह गतिसामान्यात् यथा अत्र सत् सता सौम्य संपन्नो भवति और स्वम् अपीतो भवति सदैव सौम्यदमग्रे आसीत् इत्यादिषु सत्पदः तत्पदेन परमेश्वरः प्रतिपाद्यते तथैव अन्यत्रापि समाना श्रुतिः श्रुत्यन्तरेऽपि समाना पुरुषो वै रुद्रः सन्महो नमः रुद्रः सन्नमो नमः इति केषाञ्चित् मते रुद्री यद् शतरुद्रियम् अपि यद् ये अस्माभिः किं भवति रुद्राध्यायः रुद्राष्टाध्यायी जी तस्मिन् षट्षष्टितमः षोडश षट्षष्टि मन्त्राः सन्ति कस्मिन् रुद्रसूक्ते जी नीलासूक्ते रुद्रसूक्ते जी जी रुद्रोपनिषद इति नाम भवति जी रुद्रोपनिषद पुरुषो वै रुद्रः सन्महो नमो नमः ये आरण्यकी श्रुतिः अपि आरण्यके अपि एवं वर्तते और पुरुषो वै रुद्रः सन्महो नमो नमः श्वेताश्वतरश्रुतिः अपि वर्तते यद्वा श्वेताश्वतरशाखीयानां कश्चित् ब्राह्मण आरण्यकं वा भविष्यति तत्र एवं लिखितम् जी समझ अतः सत्पदवाच्या परमेश्वर एव सत्पदवाच्यः परमेश्वर एव व्यक्तमेव अस्याम् उपनिषद् अस्याम् उपनिषद्यात्मनः सर्वोत्पत्तिः श्रूयत इत्यर्थः अस्यामेव ब्रह्मणि एव येषु तत्त्वातस्य अवलोक्यते किमपि भाष्यं शिवार्गमणिदीपिकावलोक्यते जी अदा क्रियते इतः
ईक्षत्व जातम ईक्षत्याधिकरणम जातम उपरि उपरि सार्यतम ततत्वाच गति सामान्यात् इत्यस्य शिवार्गमन दीपिका अवलोक्यते। अवगति साम्याद् इति सूत्रार्थम अभिप्रेत्य व्याचष्टे यथा इति उत्तर सूत्रम अवतारयति व्यक्तमेव इति ननु तृत्यंतर प्रसिद्धं ब्रह्मणः कारणत्वम् अप्रतिक्षिप्य मद्विद्यालम्बनेन प्रधानम् अपि कल्पभेदेन कारणम् इति लक्षणाति लक्षणातिव्याप्तिमात्रं खलु पूर्वपक्षेण आशङ्कितम्। तस्य अंतरेषु इव अस्याम् उपनिषदि प्रकरणान्तरे ब्रह्मकारणत्वश्रवणात् न कश्चित् परिहारो लभ्यते। उच्यते छान्दोग्ये सद्विद्यानन्तरं भूमिविद्या प्रवृत्ता सा सद्विद्योक्तस्यैव सच्छब्दोक्तकारणवस्तुनः विशेषान्तरोपदेशाय प्रवृत्ता। कुत एतद् अवशीयते सद्विद्या प्रकरणे तत्सत्यं स आत्मा इति नवकृत्वो अभ्यस्तस्य सत्यशब्दस्य तस्याम् एष तु वा अतिवदति यः सत्येनातिवदति इति प्रस्तुतात्मनि प्रयोगात् ततस्य विद्याद्वयस्य ऐकार्थ्यात् पूर्वपक्षशङ्कायाः परिहारो लभ्यत इति अभिप्रायः। जातम जी किंचिदेव आसुताम् व्यक्तमेवेति ननु श्रुत्यंतर प्रसिद्धं ब्रह्मणः कारणत्वं प्रतिक्षिप्य तद्विद्यालम्बनेन प्रधानमपि कल्पभेदेन कारणम् इति लक्षण अतिव्याप्तिमात्रं खलु पूर्वपक्षेण आशङ्कितम्। तस्य उपनिषदन्तरेषु इव अंतरेषु इव अस्याम् अपि उपनिषदि उपनिषद अन्यत्र उपनिषदि तु वर्तते किन्तु अस्मिन्नेव उपनिषदि छान्दोग्येऽपि प्रकरणान्तरे ब्रह्मकारणत्वं श्रूयते न कश्चित् परिहारो लप्स्यते। ब्रह्मकारणत्वस्य परिहारः न लभ्यते और महत्तत्वस्य कारणत्वं न क्वापि समर्थ्यते। छान्दोग्ये सद्विद्यानन्तरं भूमविद्या प्रवृत्ता भूमा ब्राह्मणे सा सद्विद्योक्तस्यैव सदशब्दोक्तकारणवस्तुनो विशेषान्तरोपदेशाय प्रवृत्ता। कुत एतदवसीयते सद्विद्याप्रकरणे तत्सत्यं स आत्मा इति नवकृत्वोऽभ्यस्तस्य सत्यशब्दस्य तस्यामेव तु वा अतिवदति यत् सत्येनातिवदति इति प्रस्तुतात्मनि प्रयोगात्। ये सद्विद्या ये कुत एतदवसीयते अस्माकं भाष्यकाय युक्तं संप्रदाय क्रमविहीनः सकलशास्त्रार्थविद अपि मूर्खवद् उपेक्षणीयः। यः मंत्राणां पौर्वापर्य संगतिं न जानाति कः मंत्रः कस्मिन् अर्थे उदाहरितं कस्य मंत्रेण पुनरावृत्तिः तत्र जाता सम्मूर्खवत् उपेक्षणीयः। स कदानीम् अपि वेदस्य यद्वा उपनिषदां तात्पर्यं निश्चिनोतुं न शक्यते। जी असंप्रदायविद सर्वशास्त्रविदपि मूर्खवदेव उपेक्षते। असंप्रदायविद तो ये कुत एतदवसीयते तत्संप्रदायक्रमेणैव ज्ञायते। सद्विद्याप्रकरणे तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतु इति नवकृत्वोऽभ्यस्तस्य सत्यशब्दस्य तस्यामेव तु वा अतिवदति यस् सत्येन अतिवदति प्रस्तुत्य आत्मनि प्रयोगः। ततश्च विद्याद्वयस्य ऐकार्थ्यात् विद्याद्वयस्य ऐकार्थ्यात् एकस्तु षष्ठे प्रपाठके या विद्या प्रोक्ता तस्य और अपरः भूमा ब्राह्मणे या विद्या प्रोक्ता। यदल्पं तन्मर्त्यं यो वै भूमा तत्सुखं नाल्पै सुखमस्ति इत्यादि भूमा प्रकरणे ये इससे नामैव भूमा ब्राह्मणं वर्तते। तो उभयोर्यत्र सत्शब्दस्य सामान्यत्वं षष्ठे प्रपाठके यः सत्शब्दः स एव सत्शब्दः भूमा ब्राह्मणे सत् इति पदेन निर्दिष्टः। सत्यशब्दस्य तस्याम् एव तु वा अतिवदति यत् सत्ये सत्य एता ए सत्येन यत् सत्ये एतातिवदति सत्य एता सत्येन अतिवदति। किं लिखितं स्पष्टं
पठितुं यः सत्येनाति वदति यः यः सत्येन अतिवदति तो सत्यामेवातु अधिवदति यः सत्येन अधिवदति अस्मिन् ब्राह्मणे अस्मिन् मन्त्रे यः यत् सत्यं तदैव सत्यं तत्सत्यम् आत्मा इति षष्ठे प्रपाठके नवकृत्वाभ्यस्तस्य अस्य नाम भवति षष्ठे प्रपाठके तैव सत्यम् अत्र अभिप्रेतम् ततश्च विद्याद्वयस्य ऐकार्थ्यात् पूर्वपक्षशङ्कायाः परिहारो लभ्यत इत्यभिप्रायः तस्मिन्नपि प्रकरणे सत्यम् अस्मिन्नेव सत्यं सत्यस्य और सदैव संविदमग्रे आसीत् तथा सौम्य अपीतो भवति और स्वशब्द स्वम् अपीतो भवति सत्यम् और स्व इति पदयोः ऐकार्थ्यम् अभिप्रेतम् एकस्मिन्नेव वाक्ये तो अस्मिन् प्रकरणे अपि वर्तते श्रुत्यन्तरेपि वर्तते तो श्रुत्यन्तरे कदाचित् तत्र सत्यं भिन्ने अर्थे प्रयुक्तः स्यात् तन्न तदैव एतत् सद्विद्याप्रकरणे तत्सत्यं स आत्मा इति नवकृत्वोऽभ्यस्त एव सत्यशब्दः अत्रापि भूमा ब्राह्मणेऽपि अस्मिन्नेव अर्थे प्रयुक्तः तदस्वात् भूमा विद्यायां सरति शोकम् आत्मवित् भूमा विद्यायां तरति शोकम् आत्मविद् इति आत्मनि निरूपणम् उपक्रम्य तदुपसंहारे आत्मतः प्राण आत्मतः आशा आत्मतः स्मर आत्मतः आकाश इत्यादिना प्राग उपास्यत्वेन अनुक्रान्तस्य नामादि प्राणपर्यन्तस्य वस्तुजातस्य प्रकृतौ आत्मनः उत्पत्तिं मुक्त्वा सर्वस्यापि प्रपञ्चस्य तत् उत्पत्त्युक्तोपसंहृतम् आत्मत एवेदं सर्वम् इति अतः तदेकार्थायां सद्विद्यायामपि कारणत्वेन निर्दिष्टं सत्पदवाच्यं ब्रह्मैव न प्रधानम् इत्यर्थः सिद्धम् इत्यधिकरणार्थोपसंहारः सिद्धम् इति अधिकरणोपसंहारः इक्षत्यादिकरणम् अत्र ईक्षत्यादिकरणे 12 सूत्राणि सन्ति न कति सन्ति 5 सूत्राणि सन्ति जी न 12 सूत्रपर्यन्तं जी अथो ततो जगत्कारणत्वेन सतपदवाच्यं ब्रह्म एव न प्रधानम् इति सिद्धम् अत्र आत्मत एव इदं सर्वम् आत्मना अतः तदैकार्थायां सद्विद्यायाम् अपि कारणत्वेन निर्दिष्टं सत्पदवाच्यं ब्रह्मैव न प्रधानमित्यर्थः सिद्धमित्यधिकरणार्थोपसंहारः अथ ईक्षत्यादिकरणम् जी ये ईक्षत्यादिकरणे कति सन्ति षड्सूत्राणि षट्सूत्राणि सप्तसूत्राणि इक्षतेर्न शब्दं गौणस्येन्नात्मशब्दात् तन्निष्ठस्य मोक्षोपदेशात् हेयत्ववचनाच्च प्रतिज्ञाविरोधात् स्वाप्ययात् हेयत्वावचनाच्च स्वाप्ययात् गतिसामान्यात् मध्ये प्रतिज्ञा विरोधात् अभी आसे समझे मध्ये अष्टमः प्रतिज्ञाविरोधात् स्वाप्ययात् तो गति सामान्य सप्तसूत्राणि जी ये सूत्रार्थचन्द्रिकायां एकैकं संक्षिप्य श्रीकण्ठमते आदौ भगवत्पादमते किं वर्तते और श्रीकण्ठमते और मध्वमते आनंदतीर्थमते और अन्येषां मते आनंदतीर्थमते ब्रह्मणा सर्वशास्त्रस्थ शब्द प्रवृत्ति निमित्त सकल गुणपूर्ति सिद्ध्यर्थम वाक्यवृत्तिया कृष्ण शास्त्र विषय संपूर्व सूत्रे समन्वयाद इत्यस्य अर्थान्तरतया दर्शितम् तत्र शब्दार्थभूतं वाच्यत्वं कार्ष्ण्यं च इह आक्षिप्य समर्थयति ईक्षतेरित्यादि तत् ब्रह्म अशब्दम् अशब्दवाच्यं न भवति अशब्दवाच्यं न भवति
कुतः ईक्षतेर्ज्ञानविषयत्वात् अर्थात् शब्दवाच्यं भवति। त एतस्मात् जीवघनात् परात्परं पुरुषयं पुरुषं वीक्षते इति श्रुतौ ब्रह्मणः ईश्वरत्वश्रवणात् तद्ब्रह्म शब्दवाच्यम् एव भवति इति तात्पर्यम्। गौणश्चेत् त एतस्मात् ईक्षति श्रुतियुक्तः गौणः सत्त्वादि गुणबद्धो जीव एव इति चेत् न तथा न भवति। कुतः आत्मशब्दात् ईक्षणीयवस्तुनि आत्मनि एव आत्मानं पश्येत् इति आत्मशब्दश्रवणात् इत्यर्थः। एतन्निष्ठस्य तत्र येषां मतेपि बहु सूक्ष्मेक्षिकया एव अर्थः प्रतीयते। नो चेत् ब्रह्मणा मोक्षात् यस्यानुवित्तः प्रसिद्ध आत्मा इति आत्मनिष्ठस्य पुरुषस्य मोक्षोपदेशात् आत्मशब्दः जीवे मुख्यो न भवति। गुणबद्धात्मज्ञानात् गुणनिवृत्तिरूप मोक्षानुपपत्तेः। सन्निष्ठस्य अर्थः एवं क्रियते। यतोहि तेषां मते जीवस्य भेदः जीवजीवयोर्भेदः नित्यं भवति, जीवब्रह्मणः नित्यं भवति, ईश्वरजीवयोर्भेदः नित्यं, प्रकृतिजीवयोर्भेदः पञ्चविधाः भेदाः नित्यं भवति। अत एव एभ्यः स्वमतानुसारी एव अत्र सूत्रार्थः क्रियते। जी अच्छे पाण्डुलिप्यां वर्तते। जी अस्मिन् अस्ति स्वामिचरणः। आनन्दमयाधिकरणं कतः आरभ्यष्यामः? जी स्वामी। समयः कति जातः? 7:30 भवति स्वामी। आनन्दमय उत्पत्त्यादिकरणं समाप्तम्। आनन्दमयाधिकरणं श्वः। ईक्षतेर्नाशम्। अत्र बहु भेदः अपि नास्ति। जी किञ्चित् उपरि क्रियताम्। अस्य भगवत्पादमतं विषये अनेन किं लिखितम्? सूत्रार्थचन्द्रिकायां भगवत्पादमते पुनः पठ्यताम्। भगवत्पादमते इत्थ चतुर्भिः सूत्रैः सर्वजगत्कारण सर्वज्ञ सर्ववेदांत प्रतिपाद्य ब्रह्म एव इति अत्र स्पष्टं नास्ति स्वामिचरणः। पाण्डुलिप्यां ब्रह्म एव इति किम् अस्ति स्पष्टं न प्रतिभाति। तत्र सर्ववेदांत प्रतिपाद्य ब्रह्मैव इति तत्र सत्वरजस्तमो गुणात्मक प्रधानम् एव जगत् कारणं न कश्चित् अधिष्ठातापेक्षित इति वदन्तः स्पष्टं नास्ति स्वामिचरणः। पुस्तके भवितुमर्हति। तत्त्वेन क्रियाशक्ययोगात् न जगत् कारणं ब्रह्म भवितुमर्हति। ब्रह्म न जगत् कारणं भवितुम् अर्हति। अपि तर्हि त्रिगुणात्मकत्वात् क्रियाशक्तित्वेन वदन्तः सांख्याः तवो गुणात्मकं प्रधानमेव जगत् कारणं न कश्चित् अधिष्ठाता अपेक्षिता इति वदन्तः सांख्याः। ब्रह्म कश्चित् अधिष्ठाता प्रधानमेव जगत् कारणम् अन्यः कश्चित् अधिष्ठाता नापेक्षता इति वदन्तः सांख्याः कूटस्थत्वेन क्रियाशक्ययोगात् ब्रह्म न जगत् कारणं भवितुमर्हति इति प्रतिपादयन्ति। अपि तर्हि त्रिगुणात्मकत्वात् क्रियाशक्तिमत्पात् प्रधानमेव जगत् कारणम् इति वदन्ति। छान्दोग्यगतां सद्विद्याम् अवलम्ब्य प्रवृत्तं तेषां मतं निराकर्तुम् इदमधिकरणम् अवतार्यते ईक्षतेः ईक्षितृत्वश्रवणात्। जैमिनी सूत्रे यथा यजति पदेन लक्षणया धात्वर्थो याग उच्यते तद्वदिहापि धातुवाचक ईक्षति शब्दस्तदर्थलक्षक इति बोध्यम्।
धातुवाचक ईक्षति शब्दस्तदर्थलक्षक इति बोध्यम्। ईक्षतेः ईक्ष धातुः भवति किम् अशब्दम् अवेदप्रमाणकं प्रधानम् हेतुगर्भशेष विशेषणम् एतत् न जगत्कारणं न भवति इति सूत्रार्थः। अस्य छान्दोग्ये श्रूयमाणं सदैव सौम्यदमग्रे आसीत् एकमेवाद्वितीयम् इति वक्रान्तं तदैक्षत बहुस्यां प्रजा ये य इति तत्तेजो असृजत् इत्यादिकं सद्विद्यावाक्यं तथान्यत्र श्रुतम्। आत्मा वा इदमेक एवाग्रे आसीत् नान्यत किञ्चन मिषत स ईक्षत लोकानुसृजा इति स इमान् लोकान् अनुसृजति इत्यादिकं वाक्यं च विषयः। अत्र सत्शब्दितं जगदुपादानं किं प्रधानम् उत ब्रह्म इति संशये कूटस्थस्य ब्रह्मणो ज्ञानक्रिया शक्यभावात् त्रिगुणात्मकस्य प्रधानस्य तत्सम्भवयोपपत्तेश्च आनुमानिकम् अचेतनं प्रधानमेव जगदुपादानम् इति पूर्वः पक्षः। तत्र तदैक्षत इति ईक्षितृत्वश्रवणात् अचेतनस्य प्रधानस्य चेतनधर्मभूत ईक्षितृत्वासम्भवात् कूटस्थस्यापि ब्रह्मणो मायामहिम्ना सर्वस्थाप्युपपत्तेश्च सर्वस्य अप्युपपत्तेश्च न वेदान्तेषु सांख्यकल्पितम् अचेतनं प्रधानं जगदुपादानम् आश्रयितुं युक्तम्। किन्तु सदीक्षितु चेतनं सदीक्षितृचैतनं माया किं चैतनं पाण्डुलिप्यां स्वामिचरणाः माया चैतनं मायाया महिम्ना सदीक्षितृचैतनं माया महिम्ना सर्वशक्तिमद् ब्रह्मैव जगदुपादानं भवति इत्येवाश्रयणीयम् इति सिद्धान्तः। ननु तत्तेज ईक्षत ताप ईक्षन्ते इत्यादौ अचेतनेऽपि ईक्षितृत्वश्रवणत्वप्रधानेऽपि गौणमस्तु इति आशङ्कायामिदमाह गौणश्चेत् न आत्मशब्दः। यद्रे तु यतो हि मतान्तराणि अपि ज्ञातव्यानि। जी अस्माकं पाण्डुलिप्यां स्वामिचरणाः 203 इत्यस्य अग्रे 205 अस्ति। अच्छा वह आनन्दमयोऽभ्यासात् इत्यस्य आनन्दमयोऽभ्यासे बहु तत्र भवति शास्त्रार्थः वर्तते। आनन्दमयोऽभ्यासात् आनन्दस्य मुख्यत्वम् अमुख्यत्वम् इत्यत्र विषये बहु इह ब्रह्मलक्षणस्य जगत्कारणत्वस्य शास्त्रैकसमधिगम्यस्य तान्त्रिके प्रधाने अतिव्याप्तिम् आशङ्क्य ये तांत्रिके प्रधाने यत्र तांत्रिकाः नाम किं सांख्या भवन्ति ये तांत्रिके प्रधाने अतिव्याप्तिमाशंक्य चेतनत्वादि हेतुना यथा तस्मिन् अतिव्याप्तिर्न भवति तथा निरूपितम्। अचेतने प्रधाने इव चेतने भी जीवे तन्नातिव्याप्तम् इति वक्तुम् अधिकरणान्तरम् आरभ्यते। चेतने भी जीवे अचेतने प्रधाने इव चेतने भी जीवे तन्न नातिव्याप्तम् इति वक्तुम् अधिकरणान्तरम् आरभ्यते। तस्माद्वा एतस्माद् आत्मन आकाशः सम्भूतः। श्री अग्नि स्वहास्य विचारः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद भगस्वात्म परमार्थावभासिने। अच्छा जी नारायण ओम नमः नारायण। हो रहा है।